ॐ भूः भक्तेन्द्ररेणाय नमः मावाहयामि। ॐ भुवः भक्ताङ्ग्रेणमावाहयामि। ॐ सुवः भक्ताङ्ग्रेणमावाहयामि। ॐ भूर्भुवस्वः रेणमावाहयामि। वासनार्थं अक्षतान् ಸಮರ್ಪಯಾಮಿ. ಆದ್ಮೇಲೆ ಪರಕಾಲಾಯ ನಮಃ ಅಂತ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಳ್ಳಿ. ಓಂ ಹಂಸಃ ಪರಕಾಲಾಯ ನಮಃ. ಓಂ ಭೂಃ ಪರಕಾಲಮಾವಾಹಯಾಮಿ. ಓಂ ಭುವಃ పరకాలమావాహయామి. ಓಂ ಸುವಃ పరకాలమావాహయామి. ಓಂ ಭೂರ್ಭುವಸ್ವಃ పరకాలమావాహయామి. ಆಸನಾರ್ಥಂ ಅಕ್ಷತಾನ್ ಸಮರ್ಪಯಾಮಿ. ಆದ್ಮೇಲೆ ಗೋದಾಯಿ ನಮಃ ಅಂತ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಳ್ಳಿ. ಓಂ ಮಂ ಹಂಸಃ ಗೋದಾಯೈ ನಮಃ. ಓಂ ಭೂಃ ಗೋದಾಮಾವಾಹಯಾಮಿ. ಓಂ ಭುವಃ ಗೋದಾಮಾವಾಹಯಾಮಿ. ಓಂ ಸುವಃ ಗೋದಾಮಾವಾಹಯಾಮಿ. ಓಂ ಭೂರ್ಭುವಸ್ವಃ దేవి మావాహయామి. ಆಸನಾರ್ಥಂ ಅಕ್ಷತ ಪುಷ್ಪಾನ್ ಸಮರ್ಪಯಾಮಿ. ಆದ್ಮೇಲೆ ವರವರ ಮುನಯೇ ನಮಃ ಅಂತ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಳ್ಳಿ ಎಲ್ಲರೂ ಕೂಡ. ಓಂ ಮಂ ಹಂಸಃ ವರವರ ಮುನಯೇ ನಮಃ. ಓಂ ಭೂಃ ವರವರ ಮುನಿಮಾವಾಹಯಾಮಿ. ಓಂ ಭುವಃ వరవరమునియే మావాహయామి. ಓಂ ಸ್ವಃ ವರವರ ಮುನಿಮಾವಾಹಯಾಮಿ. ಓಂ ಭೂರ್ಭುವಸ್ವಃ వరవరముని మావాహయామి. ಆಸನಾರ್ಥಂ ಅಕ್ಷತ ಪುಷ್ಪಾನ್ ಸಮರ್ಪಯಾಮಿ. ಓಂ ಸಪರಿವಾರಾಯ ನಿತ್ಯಸೂರ್ಯ ನಮಃ. ಆಸನಾರ್ಥಂ ಅಕ್ಷತಾನ್ ಸಮರ್ಪಯಾಮಿ. ಓಂ ಹಸ್ತ ಪ್ರಣಾಮ ಸ್ವಾಗತ ಪ್ರತಿಮಾ ಸ್ಥಾಪನ ಅಭಿಮುಖೀಕರಣ ಮುದ್ರಾಂ ಚತುರ್ಛೇದೋ ಹೃದಯಾಯ ನಮಃ. ಶಿರಸೆ ಸ್ವಾಹ. ಶಿಖಾಯ ವಿಷ್ಣುಬಲಾಯ ಕವಚಾಯ ನೇಸೆ ನೇತ್ರಾರ್ಘಮುಷ್ಣವೀರ್ಯಾಯ ಅಸ್ತ್ರಾಯ ಗುಣಭೂರ್ವಸಮಿತಿ ದಿಗ್ಬಂಧಃ. ಆವಾಹಿತ ಪರಿವಾರ ಭಕ್ತಾದಿಭ್ಯೋ ನಮಃ ಹಸ್ತಯೋಃ. ಓಂ ತ್ರೀಣಿ ಪದಾದಿಚಕ್ರಮೇ ವಿಷ್ಣುರ್ಗೋಪಾಲಾಭ್ಯಃ ತಥಾ ಧರ್ಮಾಣಿ ಧಾರಯन्ते ಪಾದಾರವಿಂದಯೋಃ. ಓಂ आपः पुरन्त पृथिवी पृथिवी भूता पुनातु पुनत्व ब्रह्मणस्पति ब्रह्म भूता पुनातु सर्वं पुरत्व स्वाहा मुखारविन्देन ఆచమనీయం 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 సమర్పయామి. शुद्धोदक प्रोक्षण स्नानं. ॐ आपो हिष्ठा मयो भुवस्तान ऊर्जे दधातना మహేరణాయ చక్షసే यो अश्वतमूर्तस्य भागयते हनः तस्मात् रङ्गमो यस्य क्रियाय जन्मना आपो जनयताचनः. शुद्धोदक प्रोक्षण स्नानं समर्पयामि. स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि. ॐ युवासवासाः परिवेत आघात्सवश्रेयान् भवति जायमानः साधयो मनसा जयन्तः. अवहितेभ्यो नमः साक्षस्त्रैक्मान् धारयामि. विद्यावेदं कर्म पवित्रं प्रकाशये सहज पुरस्तात्. अवहितेभ्यो नमः उपैवार्थपक्षतान् समर्पयामि. गन्धद्वारान्तरादर्शां नित्यपुष्टां मनीषिणीम्. अवहितेभ्यो नमः दिव्यपरिमळगन्धान् धारयामि. ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि. आवाहितेभ्यो नमः अलङ्करणार्थं हरिद्रा कुङ्कुमसिन्दूरचूर्णान् समर्पयामि. पुष्पैः पूजयामि. यो मां पुष्पं वेद चन्द्रमा वा अपां पुष्पं पद्मवान् कुसुमान् भवति. य एवं वेद यो वामायतनं वेद आयतनवान् भवति. ಪರಿಮಳಪತ್ರಪುಷ್ಪಾಣಿ ಸಮರ್ಪಯಾಮಿ. ಆ ಹೂವಿನ ತಟ್ಟೆ ಎಲ್ಲರಿಗೂ ಮುಟ್ಟಿ ನಮಸ್ಕಾರ ಮಾಡಿಸ್ಕೊಂಡು ಒಂದ್ಸಲ. ॐ अग्निर्वा अपामायतनम् आयतनवान् भवति. योऽग्नेरायतनं वेद आयतनवान् भवति. आपो वा अग्नेरायतनम् आयतनवान् भवति. य एवं वेद योऽपामायतनं वेद आयतनवान् भवति. परिमळपत्रपुष्पमालिकान् धारयामि. यथाशक्ति पुष्पार्चन पूजां च करिष्ये. ಚೆನ್ನಾಗಿದೆ. ॐ षठगोपाय नमः. ॐ मधुरकवये नमः. ॐ भूतनाथाय नमः. ॐ सरयोगिने नमः. ॐ बेताळयोगिने नमः. ॐ भट्टनाथाय नमः. ॐ महीसाराय नमः. ॐ कुलशेखराय नमः. ॐ योगिवाहनाय नमः. ॐ भक्ताङ्ग्रेणवे नमः. ॐ परकालाय नमः. ॐ गोदायै नमः. ॐ वरवरमुनये नमः. ಮತ್ತೆ repeat ಒಂದ್ಸಲ. ॐ विश्वक्सेनस्वरूपाय नमः। ॐ गदास्वरूपाय नमः। ॐ कौमोदकीस्वरूपाय नमः। ॐ पाञ्चजन्यस्वरूपाय नमः। ॐ नन्दकस्वरूपाय नमः। ॐ गरुडस्वरूपाय नमः। ॐ सुदर्शनस्वरूपाय नमः। ॐ कौस्तुभस्वरूपाय नमः। ॐ श्रेयस्वरूपाय नमः। ॐ वनमालास्वरूपाय नमः। ॐ स्वारङ्गस्वरूपिणे नमः। ॐ भूदेवीस्वरूपिणे नमः। ॐ शशिस्वरूपाय नमः। यथाशक्तिपुष्पार्चनपूजां समर्पयामि। अथ धूपमाग्रापयामि। ॐ मूर्धानं दिवो अरति पृथिव्या वैश्वानरमृताय जातमग्निं कविकं सम्राजं जनानामासन्नापात्रं जनयन्त देवाः। वनस्पतिरसोद्धूतो गन्धाढ्यो गन्धवत्तमः आग्रयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। आवाहितेभ्यो नमः। दिव्यपरिमळ वनस्पति धूपमाग्रापयामि। बुद्धिभ्यस्त जातवेदो भग्नं निर्रतिं मम पशुगश्च मह्यमावह जीवनं च दिशो दिश। आवाहितेभ्यो नमः। साक्षात् दीपं सन्दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनं समर्पयामि। सकर्पूरं ताम्बूलं समेत इमानि नानाविध फलानि समर्पयामि। प्रोक्ष्य परिशिच्य अमृतीकृत्य ॐ देवस्य त्वा सवितः पृथवे अश्विनोर्बाहुभ्यां पूष्णोस्ताभ्याम् ॐ हं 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 इदमिदं गृहाण स्वाहा। प्राणापानो व्यानो दानसमाना मे शुध्यन्तां ज्योतिरहं विरजा पाप्मा भूयासक स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अर्घ्यं पाद्यं आचमनं समर्पयामि। दिव्यमङ्गल नीराजनं सन्दर्शयामि। ॐ तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः। दिवेव चक्षुरासदं तद्विप्रासो विपन्यवो जाग्रवागं सस्सविन्धते विष्णोर्यत्परमं पदम्। ॐ मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैः सुप्रदायास्तु मङ्गलम्। श्रीनगर्यां महापुर्यां ताम्रपर्णिस्तरे श्रीइन्द्रणीमूलधाम्ने षड्गोपाय मङ्गलम्। शेषो वा सैन्यनाथो वा श्रीपदर्वेत्ति सात्विकैः सर्ख्याय महाप्राज्ञैः भाष्यकाराय मङ्गलम्। तुलामूलावतीर्णाय तोषिताखिलसूरये सौम्यशामाद्रमनये शेषांशायास्तु मङ्गलम्। गोविन्द मङ्गलनीराजनं समर्पयामि। ॐ राजाधिराजाय प्रसख्यदायिने नमो वयं वयै श्रवणाय कुर्महे। समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु। कुबेराय वै श्रवणाय महाराजाय नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। उपचारापदेशेन घृतान हर हर्मया अपचाराणि मां सर्वान् क्षमस्व पुरुषोत्तम। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण। जय श्रीमन्नारायण।